तस्रजाम् चन्द्राम् हिरण्मयीम् लक्ष्मीम् जाजवेदो महावः ताम् महावह जाजवेदो लक्ष्मीमनवगामिनीम् यस्याम् हिरण्यम् विन्देयङ्गामस्वम् पुरुषानहम् अश्वपूर्वाम् प्रसमद्याम् अस्विनाथ प्रबोधिनीम् श्रियम् देवीमुपह्वये स्वेर्मा देवीर्जुषताम् ताम् स्वस्मिताम् हिरण्यप्राकारमार्द्राम् ज्वलन्तीम् तृप्ताम् तर्पयन्तीम् पद्मे स्थिताम् पद्मवर्णाम् तामिहो भक्मये श्रियम् चन्द्राम् प्रभासाम् यशसा ज्वलन्तीम् श्रियम् लोके देवजुष्टामुदाराम् ताम् पद्मिनीमीम् शरणमहम् प्रपद्ये लक्ष्मीर्मे नश्यताम् त्वाम् वृणे आदित्यवर्णे तपसो हि जातो वनस्पतिस्तव वृक्षोद बिल्वः तस्य फलानि तपसानु दन्तु मायान्तरायाश्च बाह्या लक्ष्मीः उवैतुमान् देव सह कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिम् ददातु मे क्षुत्तिपासामलाम् ज्येष्ठामलक्ष्मेर्नाशयाम्यहम् अभोदिमसमर्जम् च सर्वाण्यण्डत मे गृहात् गन्धद्वारान् दुरादरिढान् नित्यमट्टाङ्गरेशिनी ईश्वरीम् सर्वभूतानाम् तामिह भक्वये श्रियम् मनसः काममागोतिम् वाचः सत्यमशीमहे पशूनाम् रोपमन्नः समयश्रेश्वयताम् यशः गर्दमेन प्रजा भूतामयि सम्भव गर्दमा श्रियम् वासय मे कुले मातरम् पद्ममालिनी आपसृजन्तश्चिग्धानि चिक्ले तपस मे गृहे निज देवीम् मातरम् श्रियम् वासय मे कुले आर्द्रामुष्करणीम् पुष्टिम् सुवर्णाम् हेम मालिनीम् सूर्याम् हिरण्मयीम् लक्ष्मीम् जातवेदो महामः आर्द्राम् यत्करणीम् यष्टिम् पिङ्गलाम् पद्ममालिनीम् चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो महावः ताम् महावह जातवेदो लक्ष्मीमनवगामिनीम् यस्याम् हिरण्यम् प्रभोदङ्गावो धास्योऽस्माने विन्देयम् पुरुषानहम् महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहे तन्ना लक्ष्मी प्रचोद